शत्रु और घर का तंत्र बाधा नाशक 11 मुखी हनुमान जी का यह उग्र तांत्रिक मंत्र बजाते ही आपका शत्रु और तंत्र बाधा घर से भागकर नष्ट हो जाएगा। अगर आपके घर की सुख शांति को कोई दुष्ट शत्रु नजर लगाना चाहता है या आपके घर में नकारात्मक शक्तियों का वास हो गया है, तो आज 11 मुखी हनुमान जी का यह वज्र ज्वाला मंत्र एक दिव्य प्रलय बनकर आएगा। भक्तों, इस मंत्र की शक्ति ऐसी है कि इसे बजाकर सुनते ही घर से शत्रु और तंत्र बाधा भागते हुए नष्ट हो जाएगा। चाहे आपके पीछे कोई मानव रूपी दुष्ट परा हो जो आपके परिवार को बर्बाद करना चाहता है, या फिर भूत प्रेत, चुड़ैल और मसान जैसी भयंकर परलौकिक बाधाएं आपके घर की दहलीज पर दस्तक दे रही हों, बजरंग बली का यह उग्र रूप हर उस शक्ति को जड़ से उखाड़ फेंकेगा, क्योंकि यह मंत्र साक्षात महाभैरव नाद के समान है, जिसकी गर्जना मात्र से दुष्ट शक्तियां दिशाएं छोड़कर भागने पर मजबूर हो जाती है। अगर आपके घर में बार बार क्लेश होता है, बीमारियां पीछा नहीं छोड़ रही, या आपको महसूस होता है कि किसी ने अभिचार कर्म यानी काला जादू करके आपके घर को बांध दिया है, तो यह मंत्र उन सभी दुष्ट शत्रु और तांत्रिक कीलनों को विदीर्ण कर देगा। 11 मुखी हनुमान जी का यह स्वरूप विपक्षी यंत्रों के प्रभाव को निष्प्रभ कर देता है और आपके घर की नकारात्मक ऊर्जा को सकारात्मक प्रकाश में बदल देता है। भक्तों, बस आप इस छोटी सी साधना में शामिल होकर 11 मुखी हनुमान जी को याद करें और इस मंत्र उच्चारण पाठ को बजाकर संख्या के अनुसार पूरा 108 बार सुने या अपने घर में चलाकर रखें। मंत्र पाठ शुरू होते ही हनुमान जी आपके घर और जीवन से सभी प्रकार के शत्रु बाधा को नष्ट करते हुए आपकी सभी मनोकामनाओं की पूर्ति अभी से करना शुरू कर देंगे। भक्तों, सच्ची श्रद्धा भाव से पूरा श्रवण करें। ओम हुरुम किलिम ठः वज्र ज्वाला मुखाय अमोघ शक्ति हस्ताय महाभैरव नादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालम सर्व तांत्रिक दोषान विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ओम हुरुम किलिम ठः वज्र ज्वाला मुखाय अमोघ शक्ति हस्ताय महाभैरव नादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालम सर्व तांत्रिक दोषान विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ओम हुरुम किलिम ठः वज्र ज्वाला मुखाय अमोघ शक्ति हस्ताय महाभैरव नादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालम सर्व तांत्रिक दोषान विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ओम हुरुम किलिम ठः वज्र ज्वाला मुखाय अमोघ शक्ति हस्ताय महाभैरव नादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालम सर्व तांत्रिक दोषान विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रयासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रयासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रयासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रयासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रयासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रयासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ। हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुम क्लीम ठः वज्र ज्वाला मुखाय अमोघ शक्ति हस्ताय महाभैरव नादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालम सर्व तांत्रिक दोषान विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रयासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुम क्लीम ठः वज्र ज्वाला मुखाय अमोघ शक्ति हस्ताय महाभैरव नादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालम सर्व तांत्रिक दोषान विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रयासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुम क्लीम ठः वज्र ज्वाला मुखाय अमोघ शक्ति हस्ताय महाभैरव नादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालम सर्व तांत्रिक दोषान विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रयासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुम क्लीम ठः वज्र ज्वाला मुखाय अमोघ शक्ति हस्ताय महाभैरव नादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालम सर्व तांत्रिक दोषान विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रयासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुम क्लीम ठः वज्र ज्वाला मुखाय अमोघ शक्ति हस्ताय महाभैरव नादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालम सर्व तांत्रिक दोषान विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रयासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुम क्लीम ठः वज्र ज्वाला मुखाय अमोघ शक्ति हस्ताय महाभैरव नादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालम सर्व तांत्रिक दोषान विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रयासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ। हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालम सर्व तांत्रिक दोषान विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रयासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालम सर्व तांत्रिक दोषान विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रयासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालम सर्व तांत्रिक दोषान विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रयासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालम सर्व तांत्रिक दोषान विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रयासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालम सर्व तांत्रिक दोषान विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रयासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालम सर्व तांत्रिक दोषान विपक्षी यंत्रस्य सकल प्रभावम विमथय विमथय सर्व दुष्ट कीलनम विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रयासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। ॐ हुरुं क्लीं ठः वज्रज्वालामुखाय अमोघ शक्ति हस्ताय महाभैरवनादाय एकादश वक्त्राय गृह कलेश निवारकाय मम सर्व अरिजालं सर्व तांत्रिक दोषान् विपक्षी यंत्रस्य सकल प्रभावं विमथय विमथय सर्व दुष्ट कीलनं विदारय विदारय अदृश्य प्रेत भयम घोर अभिचार पीड़ाम परकृत विद्वेषम च तत्क्षणम समय समय शत्रु बुद्धिम शत्रु संकल्पम शत्रु कुप्रियासान समूलम उच्चाटय उच्चाटय अपरिज्ञात संकटम गृह बाधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम गृहम रक्ष रक्ष वज्र कवच मंडलेन मम सर्वतः रक्षाम कुरु कुरु स्वाहा। जीवन भर भूत प्रेत और सभी प्रकार के शत्रु बाधा से मुक्त रहने के लिए आप सही कर्म करते रहें और 11 से 108 दिन तक नित्य दिन एक बार इस मंत्र पाठ को पूरा सुने। वीडियो को लाइक, शेयर और चैनल को सब्सक्राइब करें। हनुमान जी पर भरोसा रखें, आपका जीवन शत्रु बाधा से मुक्त हमेशा रहेगा भक्तों।